ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमद् भगवद्गीता शांकर भाष्यम द्वादशोऽध्यायः। द्वितीय अध्याय प्रभृतिषु विभूति अन्तेषु अध्यायेषु परमात्मनः ब्रह्मणः अक्षरस्य विध्वस्त सर्व उपाधि विशेषस्य उपासनम् उक्तम्। सर्व योग ऐश्वर्य सर्वज्ञान शक्तिमत् सत्व उपाधेः ईश्वरस्य तव च उपासनं तत्र तत्र उक्तम्। विश्वरूप अध्याये तु ऐश्वरम् आद्यं समस्त जगत् आत्मस्वरूपं विश्वरूपं त्वदीयं दर्शितम् उपासनार्थम् एव त्वया। तच्च दर्शयित्वा उक्तवान् असि मत्कर्म कृत् इत्यादि। अतः अहम् अनयोः उभयोः पक्षयोः विशिष्टतरबुभुत्सया त्वां पृच्छामि इति अर्जुनः उवाच। अर्जुन उवाच एवं सततयुक्ता ये भक्तास्त्वां पर्युपासते ये चाप्यक्षरमव्यक्तं तेषां के योगवित्तमाः। एवम् इति अतीत अनंतर श्लोकेन उक्तम् अर्थं परामृशति मत्कर्म कृत् इत्यादिना। एवं सततयुक्ताः नैरन्तर्येण भगवत्कर्म आदौ यथोक्ते अर्थे समाहिताः सन्तः प्रवृत्ताः इति अर्थः। ये भक्ताः अनन्यशरणाः सन्तः त्वां यथा दर्शितं विश्वरूपं पर्युपासते ध्यायन्ति। ये च अन्येऽपि त्यक्तसर्व एषणाः सन्न्यस्तसर्वकर्माणः यथा विशेषितं ब्रह्म अक्षरं निरस्तसर्व उपाधित्वात् अव्यक्तम् अकरणगोचरम्। यत् हि करणगोचरं तत् व्यक्तम् उच्यते। अञ्जेः धातोः तत् कर्मकत्वात् इदं तु अक्षरं तत् विपरीतं शिष्टैः च उच्यमानैः विशेषणैः विशिष्टम्। तत् ये अपि पर्युपासते तेषाम् उभयेषां मध्ये के योगवित्तमाः के अतिशयेन योगविदः इति अर्थः। श्री भगवान् उवाच ये तु अक्षर उपासकाः सम्यक् दर्शिनः निवृत्त एषणाः ते तावत् तिष्ठन्तु। तान् प्रति यत् व्यक्तं तत् उपरिष्टात् वक्ष्यामः। ये तु इतरे। श्रीभगवानुवाच मय्यावेश्य मनो ये मां नित्ययुक्ता उपासते श्रद्धया परयोपेताः ते मे युक्ततमा मताः। मयि विश्वरूपे परमेश्वरे आवेश्य समाधाय मनः ये भक्ताः सन्तः मां सर्वयोगेश्वराणाम् अधीश्वरं सर्वज्ञं विमुक्तरागादिक्लेशतिमिरदृष्टिं
नित्ययुक्ताः अतीत अनन्तर अध्याय अन्त उक्त श्लोक अर्थन्यायेन सततयुक्ताः सन्तः उपासते श्रद्धया परया प्रकृष्टया उपेताः ते मे मम मताः अभिप्रेताः युक्ततमाः इति नैरन्तर्येण हि ते मच्चित्ततया अहोरात्रम् अहोरात्रम् अतिवाहयन्ति अतः युक्तं तान् प्रति युक्ततमाः इति वक्तुम् किम् इतरे युक्ततमाः न भवन्ति न किन्तु तान् प्रति यत् वक्तव्यं तत् शृणु ये त्वक्षरमनिर्देश्यम् अव्यक्तं पर्युपासते सर्वत्र गमचिन्त्यं च कूटस्थमचलं ध्रुवम् ये तु अक्षरम् अनिर्देश्यम् अव्यक्तत्वात् अशब्दगोचरः इति न निर्देष्टुं शक्यते अतः अनिर्देश्यम् अव्यक्तं न केन अपि प्रमाणेन व्यज्यते इति अव्यक्तम् परि उपासते परि समन्तात् उपासते उपासनं नाम यथाशास्त्रम् उपास्यस्य अर्थस्य विषयीकरणेन सामीप्यम् उपगम्य तैलधारावत् समानप्रत्ययप्रवाहेन दीर्घकालं यत् आसनं तत् उपासनम् आचक्षते अक्षरस्य विशेषणम् आह उपास्यस्य सर्वत्र गम व्योमवत् व्यापी अचिन्त्यं च अव्यक्त्वात् अचिन्त्यम् यत् हि करणगोचरं तत् मनसा अपि चिन्त्यं तत् विपरीतत्वात् अचिन्त्यम् अक्षरं कूटस्थं दृश्यमानगुणम् अन्तर्दोषं वस्तुकूटं कूटरूपं कूटसाक्ष्यम् इति आदौ कूटशब्दः प्रसिद्धः लोके तथा च विद्या तथा च अविद्या आदि अनेक संसार बीज अंतर्दोषवत् माया अव्याकृत आदि शब्दवाच्यतया मायां तु प्रकृतिं विद्यात् मायिनं तु महेश्वरम् मम माया दुरत्यया इति आदौ प्रसिद्धं यत् तत् कूटं तस्मिन् कूटे स्थितं कूटस्थं तत् अध्यक्षतया अथवा राशिः इव स्थितं कूटस्थम् अतः एव अचलम् यस्मात् अचलं तस्मात् ध्रुवम् नित्यम् इति अर्थः सन्नियम्येन्द्रियग्रामं सर्वत्र समबुद्धयः ते प्राप्नुवन्ति मामेव सर्वभूतहिते रताः सन्नियम्य सम्यक् नियम्य उपसंहृत्य इन्द्रियग्रामम् इन्द्रियसमुदायं सर्वत्र सर्वस्मिन् काले समबुद्धयः समा तुल्या बुद्धिः येषाम् इष्ट अनिष्ट प्राप्तौ ते समबुद्धयः ते ये एवं विधाः ते प्राप्नुवन्ति माम् एव सर्वभूतहिते रताः न तु तेषां वक्तव्यं किञ्चित् मां ते प्राप्नुवन्ति इति ज्ञानी तु आत्मा एव मे मतम् इति हि उक्तम् न हि भगवत्स्वरूपाणां सतां युक्ततमत्वम् अयुक्ततमत्वं वा वाच्यं किन्तु क्लेशोऽधिकतरस्तेषाम् अव्यक्तासक्तचेतसाम् अव्यक्ता हि गतिर्दुःखम्
देहवद्भिरवाप्यते क्लेशः अधिकतरः यद्यपि मत्कर्म आदिपराणां क्लेशः अधिकः एव क्लेशः अधिकतरः तु अक्षर आत्मानां परमात्मदर्शिनां देह अभिमान परित्याग निमित्तः अव्यक्त आसक्त चेतसाम अव्यक्ते आसक्तं चेतः येषां ते अव्यक्तासक्त चेतसः तेषाम् अव्यक्तासक्त चेतसाम् अव्यक्ता हि यस्मात् या गतिः अक्षरः आत्मिका दुःखं सा देहवद्भिः देह अभिमानवद्भिः अवाप्यते अतः क्लेशः अधिकतरः अक्षर उपासकानां यत् वर्तनं तत् उपरिष्टात् वक्ष्यामः ये तु सर्वाणि कर्माणि मयि सन्न्यस्य मत्पराः अनन्येनैव योगेन मां ध्यायन्त उपासते ये तु सर्वाणि कर्माणि मयि ईश्वरे सन्न्यस्य मत्पराः अहं परः येषां ते मत्पराः सन्तः अनन्येन एव अविद्यमानम् अन्यत् आलम्बनं विश्वरूपं देवम् आत्मानं मुक्त्वा यस्य सः अनन्यः तेन अनन्येन एव केन योगेन समाधिना मां ध्यायन्तः चिन्तयन्तः उपासते तेषां किम् तेषामहं समुद्धर्ता मृत्युसंसारसागरात् भवामि न चिरात् पार्थ मय्यावेशितचेतसाम् तेषां मत् उपासन एव पराणाम् अहम् ईश्वरः समुद्धर्ता कुतः इति आह मृत्युसंसारसागरात् मृत्युयुक्तः संसारः मृत्युसंसारः सः एव सागरः इव सागरः दुस्तरत्वात् तस्मात् मृत्युसंसारसागरात् अहं तेषां समुद्धर्ता भवामि न चिरात् किं तर्हि क्षिप्रम् एव हे पार्थ मयि आवेशितचेतसां मयि विश्वरूपे आवेशितं समाहितं चेतः येषां ते मयि आवेशितचेतसः तेषां यतः एवं तस्मात् मय्येव मन आधत्स्व मयि बुद्धिं निवेशय निवसिष्यसि मय्येव अत ऊर्ध्वं न संशयः मयि एव विश्वरूपे ईश्वरे मनः संकल्प विकल्प आत्मकम् आधत्स्व स्थापय मयि एव अध्यवसायं कुर्वतीं बुद्धिम् आधत्स्व निवेशय ततः ते किं स्यात् इति शृणु निवसिष्यसि निवत्स्यसि निश्चयेन मत् आत्मना मयि निवासं करिष्यसि एव अतः शरीरपातात् ऊर्ध्वं न संशयः अत्र न कर्तव्यः अथ चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततः मामिच्छाप्तुं धनञ्जय अथ एवं यथा अवोचं तथा मयि चित्तं समाधातुं स्थापयितुं स्थिरम् अचलं न शक्नोषि चेत् ततः पश्चात् अभ्यासयोगेन चित्तस्य एकस्मिन् आलम्बने सर्वतः समाहृत्य पुनः पुनः स्थापनम् अभ्यासः तत्पूर्वकः योगः समाधानलक्षणः तेन अभ्यासयोगेन मां विश्वरूपम् इच्छ प्रार्थयस्व आप्तुं प्राप्तुं हे धनञ्जय
अभ्यासेऽप्यसमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् सिद्धिमवाप्स्यसि। अभ्यासे अपि असमर्थः असि, अशक्तः असि तर्हि मत्कर्म परमः भव। मत् अर्थं कर्म मत्कर्म तत्परमः तत्कर्म परमः मत्कर्म प्रधानः इति अर्थः। अभ्यासेन विना मत् अर्थम् अपि कर्माणि केवलं कुर्वन् सिद्धिं सत्त्वशुद्धियोगज्ञानप्राप्तिद्वारेण अवाप्स्यसि। अथैतदप्यशक्तोऽसि कर्तुं मद्योगमाश्रितः सर्वकर्मफलत्यागं ततः कुरु यतात्मवान्। अथ पुनः एतत् अपि यत् उक्तं मत्कर्मपरमत्वं तत् कर्तुम् अशक्तः असि। मद्योगम् आश्रितः मयि क्रियमाणानि कर्माणि सन्न्यस्य यत् करणं तेषाम् अनुष्ठानं सः मद्योगः। तम् आश्रितः सन् सर्वकर्मफलत्यागं सर्वेषां कर्माणां फलसन्न्यासं सर्वकर्मफलसन्त्यागं ततः अनन्तरं कुरु। यत् आत्मवान् संयतचित्तः सन् इति अर्थः। इदानीं सर्वकर्मफलत्यागं स्तौति। श्रेयो हि ज्ञानमभ्यासात् ज्ञानाध्यानं विशिष्यते ध्यानात् कर्मफलत्यागः त्यागाच्छान्तिरनन्तरम्। श्रेयः हि प्रशस्यतरं ज्ञानं कस्मात् अविवेकपूर्वकात् अभ्यासात् तस्मात् अपि ज्ञानात् ज्ञानपूर्वकं ध्यानं विशिष्यते ज्ञानवतः ध्यानात् अपि कर्मफलत्यागः विशिष्यते इति अनुषज्यते। एवं कर्मफलत्यागात् पूर्वविशेषणवतः शान्तिः उपशमः सहेतुकस्य संसारस्य अनन्तरम् एव स्यात् न तु कालान्तरम् अपेक्षते। अज्ञस्य कर्मणि प्रवृत्तस्य पूर्व उपदिष्ट उपाय अनुष्ठान अशक्तौ सर्वकर्मणां फलत्यागः श्रेयः साधनम् उपदिष्टं न प्रथमम् एव। अतः च श्रेयः हि ज्ञानम् अभ्यासात् इति उत्तर विशिष्टत्व उपदेशेन सर्वकर्मफलत्यागः स्तूयते। संपन्नसाधन अनुष्ठान अशक्तौ अनुष्ठेयत्वेन श्रुतत्वात् केन साधर्म्येण स्तुतित्वं यदा सर्वे प्रमुच्यते इति सर्वकामप्रहाणात् अमृतत्वम् उक्तं तत् प्रसिद्धम्। कामाः च सर्वे श्रौतस्मार्तकर्मणां फलानि तत्त्यागे च विदुषः ध्याननिष्ठस्य अनन्तरा एव शान्तिः इति सर्वकामत्यागसामान्यम् अज्ञकर्मफलत्यागस्य अस्ति इति तत् सामान्यात् सर्वकर्मफलत्यागस्तुतिः इयं प्ररोचन अर्था। यथा अगस्त्येन ब्राह्मणेन समुद्रः पीतः इति इदानीन्तनाः अपि ब्राह्मणाः ब्राह्मणत्वं सामान्यात् स्तूयन्ते। एवं कर्मफलत्यागात् कर्मयोगस्य श्रेयः साधनत्वम् अभिहितम्। अत्र च आत्म ईश्वर भेदम् आश्रित्य विश्वरूपे ईश्वरे चेतः समाधान लक्षणः योगः उक्तः। ईश्वर अर्थं कर्म अनुष्ठान आदि च। अथ एतत् अपि अशक्तः असि इति
अज्ञानकार्यसूचनात् न अभेददर्शिनः अक्षर उपासकस्य कर्मयोगः उपपद्यते इति दर्शयति। तथा कर्मयोगिनः अक्षर उपासना अनुपपत्तिं ते प्राप्नुवन्ति माम् एव इति अक्षर उपासकानां कैवल्यप्राप्तौ स्वातन्त्र्यम् उक्त्वा इतरेषां पारतन्त्र्यात् ईश्वर अधीनतां दर्शितवान्। तेषाम् अहं समुद्धर्ता इति यदि हि ईश्वरस्य आत्मभूताः ते मताः अभेददर्शित्वात् अक्षरस्वरूपाः एव ते इति समुद्धरण कर्मवचनं तान् प्रति अपेशलं स्यात्। यस्माच्च अर्जुनस्य अत्यन्तम् एव हित एषि भगवान् तस्य सम्यक् दर्शन अनन्वितं कर्मयोगभेददृष्टिमन्तम् एव उपदिशति। न च आत्मानम् ईश्वरं प्रमाणतः बुद्धा कस्यचित् गुणभावं जिगमिषति कश्चित् विरोधात्। तस्मात् अक्षर उपासकानां सम्यक् दर्शननिष्ठानां सन्यासिनां त्यक्त सर्व एषणानां अद्वेष्टा सर्वभूतानाम् इत्यादि धर्मपूगं साक्षात् अमृतत्वकारणं वक्ष्यामि इति प्रवर्तते। अद्वेष्टा सर्वभूतानां मैत्रः करुण एव च निर्ममो निरहङ्कारः समदुःखसुखक्षमी। अद्वेष्टा सर्वभूतानां न द्वेष्टा आत्मनः दुःखहेतुम् अपि न किंचित् द्वेष्टि सर्वाणि भूतानि आत्मत्वेन हि पश्यति। मैत्रः मित्रभावः मैत्री मित्रतया वर्तते इति मैत्रः करुणः एव च करुणा कृपा दुःखितेषु दया तद्वान् करुणः सर्वभूत अभयप्रदः सन्यासी इति अर्थः। निर्ममः मम प्रत्ययवर्जितः निरहङ्कारः निर्गत अहं प्रत्ययः सम दुःख सुख समे दुःख सुखे द्वेषरागयोः अप्रवर्तके यस्य सः समदुःख सुखः क्षमी क्षमावान् आकृष्टः अविहितः वा अविक्रियः एव आस्ते। सन्तुष्टः सततं योगी यतात्मा दृढनिश्चयः मय्यर्पितमनो बुद्धिः यो मद्भक्तः स मे प्रियः। संतुष्टः सततं नित्यं देहस्थितिकारणस्य लाभे अलाभे च उत्पन्न अलम प्रत्ययः तथा गुणवत् लाभे विपर्यये च संतुष्टः सततं योगी समाहितचित्तः यत् आत्मा संयत स्वभावः दृढ़निश्चयः दृढ़ः स्थिरः निश्चयः अध्यवसायः यस्य आत्मतत्त्वविषये सः दृढ़निश्चयः मयि अर्पित मनोबुद्धिः संकल्प विकल्प आत्मकं मनः अध्यवसाय लक्षणा बुद्धिः ते मयि एव अर्पिते स्थापिते यस्य सन्यासिनः सः मयि अर्पित मनोबुद्धिः यः ईदृशः मद्भक्तः स मे प्रियः। प्रियः हि ज्ञानिनः अत्यर्थम् अहम् स च मम प्रियः इति सप्तमे अध्याये सूचितम् तत् इह प्रपञ्चते। यस्मान्नो द्विजते लोकः लोकान्नो द्विजते च यः हर्षामर्षभयोद्वेगैः मुक्तो यः स च मे प्रियः। यस्मात् सन्यासिनः न उद्विजते
न उद्वेगं गच्छति, न संतप्यते, न संक्षुभ्यति लोकः, तथा लोकात् न उद्विजते च यः हर्ष अमर्ष भय उद्वेगैः हर्षः च अमर्षः च भयं च उद्वेगः च तैः हर्षामर्ष भयोद्वेगैः मुक्तः हर्षः प्रियलाभे अंतःकरणस्य उत्कर्षः रोमांचन अश्रुपात आदिलिंगः अमर्षः असहिष्णुता भयं त्रासः उद्वेगः उद्विग्नता तैः मुक्तः यः सः च मे प्रियः अनपेक्षशुचिर्दक्षः उदासीनो गतव्यथः सर्वारम्भपरित्यागी यो मद्भक्तः स मे प्रियः देह इन्द्रिय विषय संबंध आदिषु अपेक्षा विषयेषु अनपेक्षः निःस्पृहः शुचिः बाह्येन आभ्यन्तरेण च शौचेन संपन्नः दक्षः प्रत्युत्पन्नेषु कार्येषु सद्यः यथावत् प्रतिपत्तुं समर्थः उदासीनः न कस्यचित् मित्र आदेः पक्षं भजते यः सः उदासीनः यतिः गतव्यथः गतभयः सर्व आरंभ परित्यागी आरभ्यन्ते इति आरंभाः इह अमुत्र फलभोग अर्थानि कामहेतूनि कर्माणि सर्व आरंभाः तान् परित्यक्तुं शीलम् अस्य इति सर्वारंभ परित्यागी यः मद्भक्तः स मे प्रियः किंच यो न रुष्यति न द्वेष्टि न शोचति न काङ्क्षति शुभाशुभपरित्यागी भक्तिमान्यः स मे प्रियः यः न रुष्यति इष्टप्राप्तौ न द्वेष्टि अनिष्ट प्राप्तौ न शोचति प्रिय वियोगे न च आप्तं कांक्षति शुभ अशुभे कर्मणि परित्यक्तुं शीलम् अस्य इति शुभ अशुभ परित्यागी भक्तिमान् यः स मे प्रियः समशत्रौ च मित्रे च तथा मानापमानयोः शीतोष्णसुखदुःखेषु समसंगविवर्जितः समः शत्रौ च मित्रे च तथा मान अपमानयोः पूजा परिभवयोः शीत उष्ण सुख दुःखेषु समः सर्वत्र च संगविवर्जितः किंच तुल्यनिन्दास्तुतिर्मौनी सन्तुष्टो येन केनचित् अनिकेतस्थिरमतिः भक्तिमान् मे प्रियो नरः तुल्य निंदा स्तुतिः निंदा च स्तुतिः च निंदा स्तुति ते तुल्ये यस्य सः तुल्य निंदा स्तुतिः मौनी मौनवान् संयत संयत वाक् सन्तुष्टः येन केनचित् येन केनचित् शरीरस्थितिहेतुमात्रेण तथा च उक्तं येन केनचित् आच्छन्नः येन केनचित् आशीतः यत्र क्वचन श्यायी स्यात् तं देवा ब्राह्मणं विदुः इति किं किंच अनिकेतः निकेतः आश्रयः निवासः नियतः न विद्यते यस्य सः अनिकेतः नागारे इत्यादि स्मृति अंत अंतरात् स्थिरमतिः स्थिरा परमार्थ विषया यस्य मतिः सः स्थिरमतिः भक्तिमान् मे प्रियः नरः
अद्वेष्टा सर्वभूतानां इत्यादिना अक्षर उपासकानां निवृत्त सर्व एषणानां सन्यासिनां परमार्थज्ञाननिष्ठानां धर्मजातं प्रक्रान्तम् उपसंह्रियते ये तु धर्म्यामृतमिदं यथोक्तं पर्युपासते श्रद्धधाना मत्परमाः भक्तास्तेतीव मे प्रियाः ये तु सन्यासिनः धर्म्यम् अमृतं धर्मात् अनपेतं धर्म्यं च तत् अमृतं च तत् अमृतत्व हेतुत्वात् इदं यथोक्तम् अद्वेष्टा सर्वभूतानाम् इत्यादिना पर्युपासते अनुतिष्ठन्ति श्रद्दधानाः सन्तः मत्परमाः यथोक्तः अहम् अक्षर आत्मा परमः निरतिशया गतिः एषान्ते मत्परमाः मद्भक्ताः च उत्तमां परमार्थज्ञानलक्षणां भक्तिम् आश्रिताः ते अतीव मे प्रियाः प्रियः हि ज्ञानिनः अत्यर्थम् इति तत् सूचितं तत् व्याख्यायः इह उपसंहृतं भक्ताः ते अतीव मे प्रियाः इति यस्मात् धर्म्यम् अमृतम् इदं यथोक्तम् अनुतिष्ठन् भगवतः विष्णोः परमेश्वरस्य अतीव प्रियः भवति तस्मात् इदं धर्म्यम् अमृतं मुमुक्षुणा यत्नतः अनुष्ठेयम् विष्णोः प्रियं परं धाम जिगमिष जिगमिषुणा इति वाक्य अर्थः ओम तत्सत इति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे भक्तियोगः नाम द्वादशोऽध्यायः इति श्रीमत्परमहंसपरिव्राजक आचार्य पूज्यपाद श्रीशंकर भगवता कृतौ श्रीमद्भगवद्गीता भाष्ये भक्तियोगः नाम द्वादशोऽध्यायः। ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः हरिः ओम्।